शोभा त्वत्यनुपमा तस्यास्या मध्ये परमात्मा व्यवस्थितः स ब्रह्म शिवः हरिश्चेन्द्रसोऽक्षरः परमस्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोर्नखं वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजगं धियो अस्तभायदुत्तरगधस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोराटमसि विष्णो पृष्ठपसि विष्णोश्चत्रे स्तो विष्णो स्योरसि विष्णो ध्रुवपसि वै नवपसि विष्णवे त्वा तदस्य प्रियमभिवादो अस्या नरो यत्र देवयभो मदन्ते उरक्रमस्य हि बन्धुरित्था विष्णोपदे परमे मध्वोत्सः प्रदद्विष्णुस्तपदे वीर्याय मृगोण भीमः कुचरो गिरिष्टाः यस्योरिषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा परो मात्रया तनुवावृतेन न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसे पृथिव्या विष्णादेवत्वम् परमस्य मिच्छे विचक्रमे पृथिवी मेषयेताम् क्षेत्राय विष्णुर्मनुषे ददस्यन् ध्रुवासो अस्य गीरयोजना सह उरुक्षितगं सुजनिमाचकार तीर्देवः पृथिवी मेषयेताम् विचक्रमे धतश्च संवहित्वा प्रविष्णुरस्तु तपसस्य वीयान् वेदज्ञस्यस्तविदस्य नाम अतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विष्णुः परमपदकं सदा पश्यन्ति सूरयः दिवेव चक्षुरा तथा तद्विप्रासो विपन्यवो जातृवागं सस्समिन्धते विष्णाय वरं वदम्। वर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां जातवेदो लक्ष्मीं एहितार्क्ष्य महाभागा वैनतेज वयोधिपां सान्निध्यं कुरु पक्षीन्द्र प्रसीदत्र नमोस्तुते।
शन्नो मित्रश्च वरुणः शन्नो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रश्च वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिषं ऋतमवादिषं सत्यमवादिषं अन्मामावेद तद्वक्तारमावेद आवीन्वा वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्ततये ऋषिभ्यो